इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। विदेश मंत्री डॉक्टर एस जयशंकरः तस्य इरानी समकक्षी सैयद अब्बास आराघची च स्वस्य अन्तिमसंवादे नौवहनस्य सुरक्षायाः भारतस्य ऊर्जा सुरक्षायाः च विषयेषु चर्चां कृतवन्तः। ह्यः अपराह्णे नवदेहली नगरे प्रसारमाध्यमेन वार्तालापं कुर्वन् विदेश मन्त्रालयस्य प्रवक्ता रणधीर जयस्वालः इत्येषः अवदत् यत् गतदिनेषु द्वौ अपि मन्त्रिणौ परस्परवार्तालापं कृतवन्तौ इति। श्री जयस्वालः अवदत् यत् इरान् देशे प्रायः 9,000 भारतीयाः नागरिकाः सन्ति, तथा च भारत सर्वकारेण अनेके भारतीयाः तेहरान नगरात् सुरक्षित स्थानानि प्रति स्थानान्तरिताः सन्ति। ये अजर्बैजान आर्मेनिया देशयोः मार्गेण गन्तुम् इच्छन्ति तेभ्यः अपि वीसा द्वारा स्थलसीमायां च गन्तुं साहाय्यं करोति, येन ते वाणिज्यिक विमानयानानि पुनः प्राप्तुं शक्नुवन्ति। प्रवक्ता इतोपि सूचितवान् यत् द्वन्द्वस्य आरम्भात् परं प्रधानमन्त्री नरेन्द्र मोदी उपत्यका प्रदेशस्य अनेकैः नेतृभिः सह वार्तालापम् अकरोत् इति। मुम्बै पोताश्रये खनिज तैलपूर्णस्य पोतस्य सुरक्षितम् आगमनम् अभवत्। परह्यः एकः विशालः खनिज तैलः पोतः मुम्बै नगरं प्राप्तवान्। एषः पोतः सामरिकदृष्ट्या महत्वपूर्णस्य होर्मुज़ जलसन्धि इत्यस्मिन् मार्गेण सुरक्षिततया आगच्छत्। अमेरिका इस्राएल देशाभ्याम् इरान् उपरि कृत आक्रमणेभ्यः परं भारतम् आगच्छन् एषः प्रथमः पोतः अस्ति। मुम्बै पोताश्रयस्य अधिकारिणः सूचितवन्तः यत् अस्मिन् पोते प्रायः 1 लाख मेट्रिक टन परिमितं खनिज तैलम् अस्ति। सम्प्रति एषः पोतः जवाहर द्वीपस्थाने अस्ति, तत्र तैल निक्षेपणस्य कार्यं प्रचलति। इरान् देशस्य समीपे अमेरिका देशस्य तैलपोतस्य उपरि जाते आक्रमणे एकः भारतीयः वीरगतिं प्राप्तवान्। इरान् स्थितेन भारतीय दूतावासेन उक्तं यत् पोते स्थिताः अन्ये 15 भारतीयाः सुरक्षिताः सन्ति। तेषाम् उद्धार कृतः च। अपरपक्षे प्रातः दुबै नगरस्य क्रीक हार्बर समीपे अपि ड्रोन आक्रमणम् अभवत्, किन्तु तत्र कोऽपि हतः न जातः। अमेरिका राष्ट्रपतिः डोनाल्ड ट्रम्पः सङ्केतितवान् यत् एषः युद्धः शीघ्रमेव वार्ता सम्मेलने कृषि सः अवदत् यत् प्रधानमन्त्री प्रायः 18,000 कोटि रूप्यकाणि प्रत्यक्ष लाभ हस्तान्तरण प्रक्रियया प्रायः 9 कोटि कृषकाणां कोषेभ्यः प्रेषयिष्यति। अनेन सहैव सर्वकारेण भारत विस्तार इति AI आधारित डिजिटल मञ्चस्य प्रथमचरणस्य शुभारम्भः कृतः, येन कृषकाः कृषिसम्बद्धान् प्रश्नान् समाधातुं शक्ष्यन्ति। राज्यसभा नेता JP नड्डा जम्मू कश्मीरस्य पूर्व मुख्यमंत्री फारूक अब्दुल्ला महोदयस्य उपरि जातस्य आक्रमणस्य विषये उच्चस्तरीय अन्वेषणं कर्तुम् आश्वासनं दत्तवान्। भारतीय ऋतुविज्ञान विभागेन अद्य गुजरात राज्ये उष्णतरङ्गस्य स्थितिः अनुमानिता अस्ति। अद्य अरुणाचल प्रदेश, असम, मेघालय राज्येषु च प्रचण्ड वृष्टिः भविष्यति इति संस्थया पूर्वानुमानम् अस्ति। भारतीय ऋतुविज्ञान विभागानुसारम् अग्रिमेषु 3 दिनेषु छत्तीसगढ़, उप हिमालयी
पश्चिम बंगाल, विदर्भ, सिक्किम, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा राज्येषु च मेघवृष्टेः विद्युतस्य च आशंका अपि वर्तते। पूर्व ईशान्य भारते च तापमानं 2-3 डिग्री पर्यन्तं वर्धेत इति अपि अनुमानितम् इति वार्ताः। धन्यवादाः।